आद्यं रङ्गमिति प्रोक्तं विमानं रङ्गसमज्ञितं श्रीमुष्णं वेङ्कटाद्रिं च सालग्रामं च नैमिषं तोयाद्रिं पुष्करं शैव नरनारायणाश्रमम् अष्टौ मे मूर्तयः सन्ति स्वयं भक्ता महीदले श्रीवराहस्वामिये नमः श्रीशुतः श्रीरुद्रमुख निर्णीत मुरारी गुणसद्गता सन्दुष्टा पार्वती प्राह शङ्करं लोकशङ्करं शङ्करं लोकशङ्करं श्रीपार्वती उवाच श्रीमुष्णेशस्य महात्म्यं वराहस्य महात्मनः श्रुत्वा धृतिर्न मे जाता मनः कौतूहलाय श्रीवराहस्वामिये नमः श्रोतुं दत्तेव माहात्म्यं तस्मात् वर्णय मे पुनः श्रीशङ्कर उवाच शृणुदेवि प्रवक्ष्यामि श्रीमुष्णेशस्य वैभवं यस्य श्रवणमात्रेण महापापैः प्रमुच्यते श्रीवराहस्वामिये नमः सर्ववेषामेव तीर्थानां तीर्थराजो विधीयते श्रीवराहस्वामिये नमः नित्यपुष्करिणी नाम्नि श्रीमुष्णे या च वर्तते जाता श्रमावः पुण्य वराह श्रमवारिणा श्रीवराहस्वामिये नमः विष्णोरङ्गुष्ठसंस्पर्शात् पुण्यता खलु जाह्नवी विष्णोः सर्वाङ्गसम्भूता नित्यपुष्करिणी शुभा श्रीवराहस्वामिये नमः महानदी सहस्रेण इत्यता सङ्कता शुभा शकृत् स्नात्वा विमुक्ताकः सत्योहादि हरेः पतम् श्रीवराहस्वामिये नमः तस्या आग्नेयपाकेतु अश्वत्थशाययोदके स्नानं कृत्वा विप्पलस्य कृत्वा शापि प्रदक्षिणम् श्रीवराहस्वामिये नमः दृष्ट्वा श्वेतवराहं च मासमेकं नयेत्यदि कालमृत्युं विनिर्जित्य श्रिया परमया युतः श्रीवराहस्वामिये नमः आदिव्याधि विनिर्मुक्तो ग्रहपीठा विवर्जितः भुक्त्वा भोगाननेकां च मोक्षमन्दे व्रजे ध्रुवम् श्रीवराहस्वामिये नमः अश्वत्थमूलेर्घवारे नित्यपुष्करिणी तटे वराहकवचं जप्त्वा शतवारं जितेन्द्रियः श्रीवराहस्वामिये नमः क्षयामस्मारकुष्ठाद्यैः महारोगैः प्रमुच्यते वराहकवचं यस्तु प्रत्यहं पठते यति श्रीवराहस्वामिये नमः शत्रुपीठा विनिर्मुक्तो भूपतित्वं नवाप्नुयात् लिखित्वा तारयेत्यस्तु बाहुमूले कलेतवा श्रीवराहस्वामिये नमः भूतप्रेतपिशाचाद्याः यक्षगन्धर्वराक्षसाः छत्रवोकारकर्माणो ये सान्ये विषचन्दवः नष्टदर्पा विनश्यन्ति विद्रवन्ति दिशो दशः श्रीवराहस्वामिये नमः श्रीपार्वती उवाच दद्ब्रीहि कवशं मह्यं येन गुप्तो जगत्त्रये श्रीवराहस्वामिये नमः सञ्चरेद्देववन्मर्त्यः सर्वशत्रुविभीषणः येनाप्नोति स साम्राज्यं तन्मे ब्रूहि सदाशिवः श्रीवराहस्वामिये नमः श्रीशङ्कर उवाच शृणु कल्याणि वक्ष्यामि वराहकवशं शुभं येन गुप्तो लभेन्मर्त्यो विजयं सर्वसम्पदम् श्रीवराहस्वामिये नमः अङ्गरक्षाकरं पुण्यं महापातकनाशनं सर्वरोगप्रशमनं सर्वदुर्ग्रहनाशनं श्रीवराहस्वामिये
नमः भिक्षाभिचारकृत्यादि शत्रुपीठानिवारणं नोक्तं कस्यापि पूर्वं हि गोप्याद्गोप्यतरं यतः श्रीवराहस्वामिः नमः वराहेण पुरा प्रोक्तं मह्यं च परमेष्टिने युद्धेषु जयतं देवि शत्रुपीठानिवारणम् श्रीवराहस्वामिः नमः वराहकवचाद्युक्तो नाशुभं लभते नरः वराहकवचस्यास्य ऋषिर्ब्रह्मा प्रकीर्तितः श्रीवराहस्वामिः नमः छन्दोनुष्टुप् तदा देवो वराहो भूपरिग्रह प्रक्षाल्य पादपाणि च सम्यकाचं यवारिणा श्रीवराहस्वामिः नमः कृतस्वाङ्गकरन्यासः सपवित्र उदङ्मुखः ॐ भूर्भुवः सुवरिति नमो भूपतये विजः श्रीवराहस्वामिः नमः नमो भगवते पश्चात् वराहाय नमस्तथा एवं षठङ्गं न्यासं च न्यसेतङ्गुलिशुक्रमात् श्रीवराहस्वामिः नमः नमः श्वेतवराहाय महाकोलाय भूपते यज्ञाङ्गाय शुभाङ्गाय सर्वज्ञाय परात्मने श्रीवराहस्वामिः नमः श्रवद्दुण्टाय तीराय परब्रह्मस्वरूपिणे वक्रदंष्ट्राय नित्याय नमोऽन्दैर्नाभविक्रमात् श्रीवराहस्वामिः नमः अङ्गुलिषु न्यसेद्विद्वान् करपृष्ठतलेष्वपि ध्यात्वा श्वेतवराहं च पश्चान्मन्त्रमुदीरयेत् श्रीवराहस्वामिः नमः ॐ श्वेतं वराहवपुषं क्षितिमुत्तरन्तं शङ्गारि सर्ववरदाभययुक्तबाहुं याये निजैश्च तनुभिः सकलैरुवेदं पूर्णं विभुं सकलवाञ्छितसिद्धयेजम् श्रीवराहस्वामिः नमः वराहः पूर्वतः पादु दक्षिणे दण्डकान्तकः हिरण्याक्ष हरः पादु पश्चिमे गदयायुतः श्रीवराहस्वामिः नमः उत्तरे भूमिहृत्पादु अतस्तात् वायुवाहनः ऊर्ध्वं पादु ऋषिकेशो दिग्विदिक्षु गदाधरः श्रीवराहस्वामिः नमः प्रातः पादु प्राजानाथ कल्पकृत्सङ्गमे वतु मध्याह्ने वज्रकेशस्तु सायाह्ने सर्वपूजितः श्रीवराहस्वामिः नमः प्रदोषे पादु पद्माक्षो रात्रौ राजीवलोचनः निचीन्द्रगर्वः पादु पादूषः परमेश्वरः श्रीवराहस्वामिः नमः अडव्यामग्रज पादु गमने गरुडासनः स्थले पादु महातेजाः जले पाद्वभवनीपतिः श्रीवराहस्वामिः नमः गृहे पादु गृहाध्यक्ष पद्मनाभ पुरोवतु चिल्लिका वरदः पादु स्वग्रामे करुणाकरः श्रीवराहस्वामिः नमः रणग्रे दैत्यः पादु विषमे पादु चक्रभृत् रोगेषु वैद्यराजस्तु गोलो व्याधिषु रक्षतु श्रीवराहस्वामिः नमः तापत्रयार्तभूमूर्तिः कर्मपाशाश विश्वकृत् क्लेशकालेषु सर्वेषु पादु पद्मापदिर्विभुः श्रीवराहस्वामिः नमः हिरण्यगर्भः संस्तुत्यः पादौ पादु निरन्तरं कुल्पौ गुणाकरः पादु जङ्गे पादु जनार्दनः श्रीवराहस्वामिः नमः चानूष जयकृत् पादु पादूरु पुरुषोत्तमः रक्ताक्षो जगने पादु कटिं विश्वं भरोवतु श्रीवराहस्वामिः नमः पार्श्वे पादु सुराध्यक्षः पादु कुक्षि परात्परः
दांष्ट्रहस्तनः पादु कण्ठं पादु विमुक्तिदः प्रभञ्जनपतिर्बाहु करो काम पितावतु श्रीवराहस्वामिये नमः हस्तौ अंसपति पादु पादु सर्वाङ्गुलीर्हरिः सर्वाङ्कच्चिभुगं पादु पादोष्टौ कालनेमिः श्रीवराहस्वामिये नमः मुखं तु मधुहा पातु दन्तान् दामोदरावतु नासिकामव्ययः पादु नेत्रे सूर्येन्दुलोचनः श्रीवराहस्वामिये नमः पालं कर्मफलाध्यक्षः पादु कर्णौ महारथः शेषसायी शिरः पातु केशान् पादु निरामयः श्रीवराहस्वामिये नमः सर्वाङ्गं पादु सर्वेशः सदा पादु सतीश्वरः इतीतं कवशं पुण्यं वराहस्य महात्मनः श्रीवराहस्वामिये नमः यः पठेत् शृणुयात्वापि तस्य मृत्युर्विनश्यति तं नमस्यन्ति भूतानि पीताः साञ्चरिपाणयः श्रीवराहस्वामिये नमः राजतस्य भूयं नास्ति राज्यभ्रंशो न जायते यन्नामस्मरणात् पीताः भूतवेतालराक्षसाः श्रीवराहस्वामिये नमः महारोगाश्च नश्यन्ति सत्यं सत्यं वदाम्यहं कण्ठे तु कवशं बद्ध्वा वन्द्या पुत्रवती भवेत् श्रीवराहस्वामिये नमः शत्रुसैन्यक्षयप्राप्तिः दुःखप्रशमनं तदा उत्पादद्धुर्निमित्तादि सुसिदारिष्टनाशनम् श्रीवराहस्वामिये नमः ब्रह्मविद्या प्रबोधं च लभते नात्र संशयः धृत्वेदं कवचं पुण्यं मान्दादा परवीरः श्रीवराहस्वामिये नमः जित्वा तु साम्बरीं मायां दैत्येन्द्रानवतीक्षणात् कवचेनावृतो भूत्वा देवेन्द्रो अभिशुरारिः श्रीवराहस्वामिये नमः भूम्योपदिष्टकवच धारणान्नरगोऽपि च सर्वाभत्यो जयी भूत्वा महतीं कीर्तिमाप्तवान् श्रीवराहस्वामिये नमः अश्वत्थमूलेर्गवारे नित्यपुष्करिणी तटे वराहकवशं जप्त्वा शतवारं पठे यति श्रीवराहस्वामिये नमः अपूर्वराज्यसम्प्राप्तिं नष्टस्य पुनरागमं लभतेनात्र सदेहः सत्यमेदन् मयोदितम् श्रीवराहस्वामिये नमः जप्त्वा वराहमन्त्रं तु लक्षमेकं निरन्तरं दशांशं दर्पणं होमं पायसेन कृतेन च श्रीवराहस्वामिये नमः कुर्वन्त्रिकालसन्ध्यासु कवचेनावृतो यति भूमण्डलाधिपत्यं च लभते नात्र संशयः श्रीवराहस्वामिये नमः इदमुक्तं मया देवी गोपनीयं दुरात्मनां वराहकवचं पुण्यं संसारार्णवतारकम् श्रीवराहस्वामिये नमः महापातककोटिघ्नं भुक्तिमुक्तिफलप्रदं वाष्यं पुत्राय शिष्याय सद्भृताय सूदीमदेत् श्रीवराहस्वामिये नमः श्रीशुतः इति पत्यर्वशः श्रुत्वा देवी सन्दुष्टमानसा विनायकगुहौ पुत्रौ प्रभेतद्वौ सुरार्चितौ श्रीवराहस्वामिये नमः कवचस्य प्रभावेन लोकमाता च पार्वती यैदं शृणुयान्नित्यं यो वा पठति नित्यशः श्रीवराहस्वामिये नमः स मुक्तः सर्वपापेभ्यो विष्णुलोके महीयते विष्णुलोके महीयते श्रीवराहस्वामिये नमः विष्णुलोके
विष्णुलोके महीयते। इति श्री वराहकवचम्